अथ द्वादशोऽध्याय अर्जुन उवाच एवं सततयुक्ता ये भक्ता सम्पोपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमः श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया पर्युपेतास्ते मे युक्ततमा मता ये त्वक्षरमनिर्देश्यं व्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कुटस्थलम् अचलं ध्रुवं सन्नियम्य इन्द्रियं ग्रामं सर्वत्र समबुद्धय ते प्राप्नुवन्ति मामेव सर्वभूतैते रताः कलेषु अधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गति दुःख देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्परा अनन्येव योगेन मां ध्यायन्त उपासते तेषां समृद्धर्ता ये मृत्यु संसारसागर भवामि न चिरात् पार्थ मय्यावेशितचेतसा मय्येव मनाथस्व मयि बुद्धिनिवेशय निवसिष्यसि मय्येव अत ऊर्ध्वं न संशय अथ चित्तसमाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि श्रेयो हि ज्ञानम् अभ्यासः ज्ञानं ध्यानं विशिष्यते ध्यानात् कर्मफलत्यागः ततः कुरु यथा